चक्रे वायव्यानारण्याग्राम्याशये तस्मादज्ञा सर्वोदरिचः सामान्यतीरे छन्दागुषीतीरे तस्माद्यजुस्तस्मादयायत तस्मादस्मायायन्दये केजो भयतः गावो हयतीरे तस्मादस्मायाताय भयः तं जन्यं गन्धातमग्रतः तेन देवा अययन्त सभ्यारिघयश्च ये पूरुकं जददो व्यदिताभ्यगल्वयन्ना मोघं किमस्यासीत् किं बाहो किमोरोपादा उच्यैते ब्राह्मणोऽस्य मुखमासीत् चोत्रो अजायत चन्द्रमा मनसो जातचक्षो सूर्यो अजायत श्रोत्रान् वाजश्चक्रानश्च मुखादग्निरजाय नाभ्यायासीदन्तरिक्षगुं कृष्णयोः समवर्तत पदव्यां गोविन्दिशः श्रोत्रान् तथा लोकान् नाभ्यायासीदन्तरिक्षगुं कृष्णयोः समवर्तत पदव्यां गोविन्दिशः श्रोत्रान् तथा लोकान् नाभिका देवायज्ञमदन् वसन्तो शासीदायं ग्रेघमज्महन् ॐ सन्परिदायते सप्तसमिदाः गिराः देवायज्ञदन्तन्नवाना पुरुगन् वजुं मादिनेन यज्ञमययन्त देवास्तानि धर्माणि प्रथमान्यासञ्जदेहनाथं महिमानः यत पूर्वे साध्याः सन्ति देवा ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै